सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। श्रीमद्देवी भागवतमाहात्म्यं प्रथमोऽध्यायः। सृष्टव्या सर्गरूपा जगदवनविधौ पालिनीया च रौद्री संहारे चापि यस्या जगदतमखिलं क्रीडनं या पराख्या पश्यन्ती मध्यमादो तदनु भगवती वैखरी वर्णरूपाम् सास्मद्वाजं प्रसन्ना विधिहरिगिरि शारदादिलालङ्कररोधु नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ऋषय ऊचुः सूदजीवसमा बह्वीर्यस्त्वं श्रावयसीह नः कदा मनोहरा पुण्या व्यासशिष्यमहामते। सर्वपापकरं पुण्यं विष्णोचरितमद्भुतम् अवतारकथोपेतम् अस्माभिर्भक्तिदश्रुतम्। शिवस्य चरितं दिव्यं भस्मरुद्राक्षयोस्तदा सेतिहासं च माहात्म्यं श्रुतं तव मुखाम्बुजात्। अधुना श्रोतुमिच्छामः पावनात् पावनं परं भक्तिमुक्तिप्रदं नृणाम् अनायासेन सर्वशः। तत्त्वं ब्रूहि महाभाग येन सिद्ध्यन्ति मानवाः कलावपि वरं तत्त्वो न विद्मः संशयच्छिदम्। सूत उवाच साधु पृष्टं महाभाग लोकानां हितकाम्यया सर्वशास्त्रस्य यत्सारं तद्वो वक्ष्याम्यशेषतः। तावद्गर्जन्ति तीर्थानि पुराणानि व्रतानि च यावन्न श्रूयते सम्यक् देवी भागवतं नरैः तावत् पापाडवी नृणां केशदादभ्रकण्टका यावन्न परशु प्राप्तो देवी भागवताभिधः तावत् क्लेशावहं नृणाम् उपसर्गमहातमः यावनैवोदयं प्राप्तो देवी भागवतोक्ष्णगुः। ऋषय ऊचुः सूतसूदमहाभाग वदनो वदतां वर कीदृशं तत्पुराणं हि विधिस्तच्छ्रवणे च कः कदिभिर्वासरैरेद श्रोतव्यं किं च पूजनं कैर्मानवैश्रुतं पूर्वं कान् कामानवाप्नुयुः। सूत उवाच विष्णोरंशो मुनिर्जादाः सत्यवत्यां पराशरात् विभज्य वेदां चतुरः शिष्यानध्यापयत् पुरा। व्रत्यानां द्विजबन्धूनां वेदेष्वन्नधिकारिणां स्त्रीणां दुर्मेधसां नृणां धर्मज्ञानं कथं भवेत् विचार्यैतदु मनसा भगवान् बादरायणः पुराणसंहितां दध्यौ तेषां धर्मविधिस्तया। 18 पुराणानि सकृत्वा भगवान् मुनिः मामेवाध्यापयामास भारताख्यानमेन च। देवी भागवतं तत्र पुराणं भोगमोक्षदम् स्वयं तु श्रावयामास जनमेजय भूपतिम्। पूर्वं यस्य पिता राजा परीक्षित्तक्षका निहना सन्दष्टस्तस्य संशुद्ध्यै राज्ञा भागवतं श्रुतं नवभिर्दिवसै श्रीमद्वेदव्यासामुखाम्बुजात् त्रैलोक्यमातनं देवीं पूजयित्वा विधानतः नवाहयज्ञे सम्पूर्णे परीक्षिद्दभिभूपतिः दिव्यरूपधरो देव्या सालोक्यं तत्क्षणादगात्। पितुर्दिव्यां गतिं राजा विलोक्य जनमेजयः व्यासं मुनिं समभ्यर्च्य परां मुदमवापः। 18 पुराणानां मध्ये सर्वोत्तमं परं देवी भागवतं नाम धर्मकामार्थमोक्षदम्। ये शृण्वन्ति सदा भक्त्या देव्या भागवतीं कथां तेषां सिद्धिर्न दूरस्था तस्मात् सेव्या सदा नृभिः। दियमर्थं तदर्थं वा मुहूर्तं क्षणमेव वा ये शृण्वन्ति नरा भक्त्या न तेषां दुर्गति क्वचित्। सर्वयज्ञेषु तीर्थेषु सर्वदानेषु यत्फलं सकृत्पुराणश्रवणात् तत्फलं लभते नरः। कृदादौ बहवो धर्माः कलौ धर्मस्तु केवलं पुराणश्रवणादन्यो विद्यते नापरो नृणाम्। धर्माचारविहीनानां कलावल्पायुषां नृणां व्यासो हिताय विदधे पुराणाख्यं सुदारसम्।
सुधां पिबन्नेग एव नरस्यादज्जरामरः देव्या कदामृतं कुर्यात् कुलमेवाजरामरम् मासानां नियमो नात्र दिनानां नियमोऽपि नः सदा सदा सेव्यं देवी भागवतं नरैः आशिन्ये मधुमासे वा तपोमासेषु च तदा चतुर्षु नवरात्रेषु विशेषात् फलदायकम् अदो नवाहयज्ञोऽयं सर्वस्मात् पुण्यकर्मणः फलादिकप्रदानेन प्रोक्तः पुण्यप्रदो नृणां ये दुर्हृद पापरता विमूढा मित्रद्रुहो वेद विनिन्दकाश्च हिंसारता नास्तिकमार्गस्था नवाहयज्ञेन पुनन्दिते कलौ परस्वदाराहणेति लुब्धा ये वै नर कल्मषभारभाजका गोदेवता ब्राह्मण भक्तिहीना नवाहयज्ञेन भवन्ति शुद्धाः तपोभिरुन् ग्रैर्व्रतस्तीर्थसेवनैर्दानैरकेनैर्नियमैर्मपैश्च हुतैर्जपैर्च फलेन लभ्यते नवाहयज्ञेन तदाप्यते नृणां तदा न गङ्गा न गया न काशी न नैमिषं नो मथुरा न पुष्करं पुनादि सद्यो बदरीवनं नो यदा हि देवी मक एष विप्राः अदो भागवतं देव्याः पुराणं परतः परं धर्मार्थः काममोक्षाणाम् उत्तमं साधनं मदम् अश्विन्यस्य सिते पक्षे कन्या राशिगदे रवौ महाष्ट्यमां समभ्यच्य हेमसिंहासनस्थितं देवी प्रीतिपदं भक्त्या श्रीभागवतपुस्तकं दद्याद्विप्राय योग्याय स देव्या पदवीं लभेत् देवी भागवतस्यापि श्लोकं श्लोकार्धमेव वा भक्त्या यश्च पठे नित्यं स देव्या प्रीतिभाग भवेत् उपसर्गभवं घोरं महामारी समुद्भवम् उत्पादन्नखिलांश्चापि हन्ति श्रवणमात्रतः बालग्रहकृतं यच्च भूतप्रेतकृतं भयं देवी भागवतस्यास्य श्रवणाद्यादिदूरतः यस्तु भागवतं देव्याः पठेद्भक्त्या शृणोति वा धर्मर्थं च कामं च मोक्षं च लभते नरः श्रवणाद्यद्वसुदेव्योऽस्य प्रसन्नान्वेषणे गतं चिरायुधं प्रियं पुत्रं कृष्णं लब्ध्वा मुमोदः य एतां शृणुयाद् भक्त्या श्रीमद्भागवतीं कथां भुक्तिं मुक्तिं स लभते भक्त्या यश्च पठेधिमाम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् रोगी रोगात् प्रमुच्येत श्रुत्वा भागवतामृतं वन्द्या वा काकवन्द्या वा मृतवत्सा च याङ्गना देवी भागवतं श्रुत्वा लभेत् पुत्रं चिरायुषं पूजितं यद्गृहे नित्यं श्रीभागवतपुस्तकं तद्गृहं तीर्थभूतं हि वसदां पापनाशकम् अष्टम्यां वा चतुर्दश्यां नवम्यां भक्तिसंयुतः यः पठेत् शृणुयाद्वापि स सिद्धिं लभते परां पठन् द्विजो देवी विदग्रणीत् भवेत् बाहुप्रजादो धरणिपति स्यात् वैश्यः पठन् वित्तसमृद्धिमेधि शूद्रोऽपि शृण्वन् स्वकुलोत्तमः स्यात् इति श्रीस्कन्दपुराणे मानवकण्ठे देवी भागवतमाहात्म्ये प्रथमोऽध्यायः। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।